नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। इंटेलिजेंस ब्यूरो IB मेधाविनः तपन कुमार टेक्का महोदयस्य कर्मविरामः एकवर्षमपि आयामयित्वा केन्द्रसर्वकारः विज्ञापनं कृतवान्। जम्मूकाश्मीरे राज्यस्य उत्तरपूर्वराज्यानां भीकरप्रवर्तनं विरुध्य तपन कुमार महोदयेन कृतसेवनस्य पश्चात्तले एव द्विवारमपि अस्य कर्मविरामसमयः दीर्घीकर्तुं केन्द्रसर्वकारः निश्चिगाय। 1989 वर्षे हिमाचलप्रदेश केडर IPS कर्मकरः सः 2020 वर्षे जून मासे इंटेलिजेंस ब्यूरो IB संघस्य अत्युन्नतां पदवीम् आरूढवान्। मोषणव्यापारम् आरोप्य अनन्तपुरी पेरूर्कड रक्षि आस्थाने बिन्दुनामकं दलितविभागस्त्रियम् अन्याये निगृहीते सम्भवे रक्षिपुरुषभागात् स्खालित्यम् अजायत इति श्री पिणराई विजयः प्रस्तौति स्म। कोळिकोड अतिथिमन्दिरे LDF सर्वकारस्य चतुर्थवार्षिकाघोषभागे सञ्जातपत्रसम्मेलने एव मुख्यमन्त्री रक्षिपुरुषस्खालित्यम् असूचयत्। धन्यवादः।